वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयम्। पूर्वस्मिन् पाठे तुल्यास्य प्रयत्नं सवर्णम् इति सूत्रस्य कश्चित् भागः आलोचितः। तुल्यास्य प्रयत्नं सवर्णम् इति सूत्रे किमुक्तमिति चेत् एकः वर्णः अपरवर्णस्य सवर्णसंज्ञकः भवति। सवर्णः इति संज्ञा वर्तते। एकः वर्णः अपरस्य, यथा यदुदाहरणोक्तं द्वौ भ्रातरौ चेत्, यथा लक्ष्मणः रामश्च द्वौ भ्रातरौ, तर्हि रामोऽपि भ्राता लक्ष्मणोऽपि भ्राता। तद्वत् परस्परं सवर्णसंज्ञा। यदि ककार ककारः खकारश्च इति अनयोः अ, सवर्णसंज्ञा भवति, तर्हि ककारः खकारस्य सवर्णः, खकारः ककारस्य सवर्णः। एवञ्च सावर्ण्यनिर्णयकाले तेषां वर्णानां मुखे उच्चारणस्थानम् आस्यम् एवञ्च आभ्यन्तरप्रयत्नः इति एतद्द्वयं द्रष्टव्यं भवति। आस्यम् आभ्यन्तरप्रयत्नश्च इति एतद्द्वयं यदि तुल्यं सदृशं, तर्हि तौ वर्णौ परस्परं मिथः सवर्णसंज्ञकौ इति उक्तमस्ति। अतः एव उच्चारणस्थाननिर्णयः कर्तव्यः आपद्यते। स च कृतः। ए- एवञ्च प्रयत्नः कः इत्यपि द्रष्टव्यं भवति। तस्मात् तत्र उक्तं यत्नो द्विधा आभ्यन्तरः बाह्यश्च आद्यश्चतुर्धा इति एवं रूपेण आभ्यन्तरप्रयत्नविषये अस्माभिः आलोचना कृता। एवञ्च यदा आभ्यन्तरप्रयत्नः ज्ञातः, उच्चारणस्थानानि ज्ञातानि, तदानीं वर्णानां सवर्णसंज्ञानिर्णयः कर्तुं शक्यते। स च अस्माभिः निर्णयः अपि कृतः। कानिचन उदाहरणानि दृष्टानि, कानिचन अवशिष्यन्ते। सावर्ण्यनिर्णयविषये किञ्चित् अवशिष्यते, किञ्चित् उक्तमस्ति। तत्र अस्माभिः अ, अकार हकारयोः, अकारस्य हकारेण सह सावर्ण्यं भवति न वा इति विषये आलोचना कृता। एवञ्च तत्र या समस्या उत्पन्ना, यत् अकारस्य उच्चारणस्थानं हकारस्य च उच्चारणस्थानं कण्ठः एव, अकुह विसर्जनीयानां कण्ठः इति वचनात् अकारस्य स्वराणाम् ऊष्मणाञ्च आभ्यन्तरप्रयत्नः विवृतः इत्यपि पठितमस्ति। तस्मात् अकारस्य अथवा आकारस्य प्रक्रियादशायां तु अकारस्यापि स्वभावतः आकारस्य च आभ्यन्तरप्रयत्नः विवृतः। हकारस्य हकारः ऊष्मा, तस्मात् तस्यापि आभ्यन्तरप्रयत्नः विवृतः एव। एवं रूपेण अकार हकारयोः सावर्ण्यं प्राप्तम् इति स्थितिः। तद्वारणाय पाणिनिना सूत्रं रचितं नाझ्झलौ इति। तस्य सूत्रस्य भावः अयं: स्वराणाम् ऊष्मणाञ्च अथवा व्यञ्जनानां यदि कथञ्चित् सावर्ण्यं प्राप्तं तन्मा भूत्। तस्मात् इदं निषेधसूत्रं वर्तते। तेन किम् आयातम् इति चेत् स्वराणां व्यञ्जनानां च सावर्ण्यं न भवतु। स्वराणां व्यञ्जनैः स्वरः व्यञ्जनस्य न सवर्णः, व्यञ्जनं स्वरस्य न सवर्णः इति एवम् अत्र भावः वर्तते। इतोपि ईषद्विषयः अवशिष्यते, तद्विषये अस्माभिः
किञ्चित् आलोचनीयमस्ति। पाणिनिमुनिना एकम् अत्र यत् नाज्झलम् इति सूत्रं कृतमस्ति, तेन किमुक्तं चेत् स्वराणां व्यञ्जनानां च सावर्ण्यं न भवति इति। तत्र अपरं च अष्टाध्याय्याम् एकं सूत्रमस्ति, पाणिनिमुनिना रचितम् अन्तिमं तत् सूत्रम्। अष्टाध्याय्यां सर्वाणि सूत्राणि सन्ति, तत्र अन्तिमं सूत्रं वर्तते अ अ इति। इत्येव सूत्रमस्ति अ अ। एतत् सूत्रं तु नालोचितं, परन्तु अस्य भावः इतः पूर्वम् अस्माभिः आलोचितः, यत् ह्रस्वस्य अवर्णस्य आभ्यन्तरप्रयत्नः संवृतः, प्रक्रियादशायां तु विवृतः इति वचनं गतम्। प्रकृ अकारस्य प्रक्रियादशायां विवृतः प्रयत्नः, परन्तु पाणिनिमुनिना क्वापि तथा उक्तं वा इति। तर्हि यत् अन्तिमं सूत्रमस्ति तत्र अ अ इति लिखितमस्ति, तेन किं बोद्धव्यं? प्रथमः अवर्णः संज्ञी वर्तते, द्वितीयः वर्णः संज्ञा वर्तते इति बोद्धव्यं, यतोहि अ, विधेयं परं भवति। तर्हि प्रथमः अवर्णः विवृतः वर्तते। तत्र यदि किञ्चित् पटलं प्रदर्शयामि, लेखनं करोमि चेत् सौकर्याय भवेत्। तत्र सूत्रमस्ति अ अ इति सूत्रमस्ति, अन्तिममिदं सूत्रम्। अष्टमाध्याये चतुर्थपादे प्रायः अष्टषष्टितमं सूत्रं स्यात्। तर्हि यः अयं प्रथमः अकारः वर्तते सः विवृतः, आभ्यन्तरप्रयत्नविवृतः, द्वितीयः अकारः संवृतः इति अत्र भावः वर्तते। किम् अत्र बोद्धव्यं? तर्हि प्रथमः अकारः संज्ञी वर्तते, द्वितीयश्च संज्ञा वर्तते। किम् आयाति अनेन, किं लभ्यते अनेन? तर्हि तत्र एवम् अत्र बोद्धव्यं यत् प्रक्रियायाम् अकारः विवृतः गृहीतः। पाणिनीय व्याकरणे अष्टाध्यायी ग्रन्थे प्रक्रिया वर्तते, तत्र सर्वत्र अकारः विवृतः वर्तते। यदा अष्टाध्यायीं समाप्य बहिर्गच्छामः, यथा एवं चिन्तयामः, वृद्धिरादैच् इति प्रथमसूत्रात् अस्माभिः प्रवेशः कृतः, प्रवेशं कृत्वा क्रमशः अग्रे गताः, अन्तिमं सूत्रं पठित्वा बहिर्गताः। यथा कुत्रचित् उद्योगे तत्र किमपि परिष्कृतम् अन्तिमं वस्तु निर्मीयते, तद्वस्तु निर्माणार्थं पूर्वं किमपि द्रव्यम् आनीयते, तद्द्रव्यं तत् उद्योगशालां प्रविशति, ततः परं तदुपरि संस्काराः भवन्ति, संस्कारोत्तरं तत् पुनः बहिर्गच्छति। तद्वदत्र वृद्धिरादैच् इति सूत्रेण प्रवेशं कुर्मः, अन्तिमसूत्रेण इदं यद् अन्तिमं सूत्रमस्ति एतद्द्वारा बहिर्गच्छामः। मध्ये सर्वत्र प्रक्रिया वर्तते। तर्हि प्रक्रियादशायाम् आकारः विवृतः वर्तते अष्टाध्याय्यां। यदा अष्टाध्यायीं समाप्य व्यवहारं गच्छामः, बहिर्गच्छामः, व्यवहारार्थं गच्छामः, भाषाप्रयोगार्थं गच्छामः, तदा अयं विवृतः अकारः संवृतः कर्तव्यः, एवं बहिर्गन्तव्यम्। यतोहि यथा कश्चित् कर्मचारी कुत्रचित् कार्यार्थम् उद्योगशालां प्रविशति, तत्र तस्य वस्त्रपरिधानं करोति, तत् कार्यार्थं यद् अनुकूलं वस्त्रम् अस्ति तत् परिदधत्ते। यदा बहिर्गच्छति पुनः तानि वस्त्राणि त्यक्त्वा सामान्यं वस्त्रं परिधत्ते। तद्वदत्र
प्रक्रियादशायाम् अकारः विवृतः आसीत्, अधुना सः कार्यं समाप्य बहिर्गच्छति, तदा सः संवृतः भवति इति एतद् बोधनाय पाणिनिना इदं सूत्रं रचितम्। एवञ्च अयं विषयः गतः। ततः परम् ए ऐ इति अनयोः किञ्चित् विचारः कर्तव्यः। एतेषाम् उच्चारणस्थानविषये अस्ति एदैतोः कण्ठतालु इति उक्तमस्ति। एदैतोः कण्ठतालु, तर्हि आस्यं किम् इति चेत् हास्यमस्ति, एदैतोः कण्ठतालु इति। आभ्यन्तरप्रयत्नः कः? आभ्यन्तरप्रयत्नः वयं जानीमः, विवृतं तद्वचनं स्मर्तव्यं भवति। विवृतं स्वराणाम् ऊष्मणाञ्च इति वाक्यमस्ति। तर्हि स्वराणाम् आभ्यन्तरप्रयत्नः कः? विवृतः। एते स्वराः, एतौ स्वरौ स्तः, एतयोः आभ्यन्तरप्रयत्नः विवृतः एव। तस्मात् एकारस्यापि आभ्यन्तरप्रयत्नः विवृतः, ऐकारस्यापि आभ्यन्तरप्रयत्नः विवृतः एव। तर्हि उच्चारणस्थानं तुल्यं वर्तते, सदृशं वर्तते, अपि च तेषाम् आभ्यन्तरप्रयत्नः अपि तुल्यः अथवा सदृशः वर्तते। तेन ए ए ऐ इति अनयोः सावर्ण्यं प्राप्तम्, परन्तु तयोः सावर्ण्यं न अङ्गीक्रियते। एतयोः सावर्ण्यं न भवति। अ, कुतः इति चेत् पृथग् उच्चारणबलात् पाणिनिमुनिना अ, यथा अकार आकारयोः सावर्ण्यं भवति, तस्मात् आकारस्य उच्चारणं माहेश्वरसूत्रेषु नास्ति। एतयोः सावर्ण्यं वर्तते, एकस्य ग्रहणने अपरस्य ग्रहणं भवति, तस्मात् आकारस्य उच्चारणस्य आवश्यकता नास्ति। परन्तु माहेश्वरसूत्रेषु ए ए ओम् इति सूत्रं वर्तते, ऐ औच् इति सूत्रं वर्तते। तर्हि अत्र एकार ऐकारयोः पृथक् ग्रहणं कृतमस्ति। यदि सावर्ण्यं स्यात् तर्हि पृथक् ग्रहणं न कुर्यात्, परन्तु कृतमस्ति। तेन इदं ज्ञायते यत् अनयोः सावर्ण्यं न अभिप्रेतम्। एवमेव यथा एकार ऐकारयोः सावर्ण्यं न अभिप्रेतं, तद्वत् ओकार औकारयोः अपि बोद्धव्यम्। ओकारः औकारः इति अनयोः उच्चारणस्थानं किमिति चेत् कण्ठोष्ठं, कण्ठोष् कण्ठोष्ठम् उच्चारणस्थानम्। एवञ्च आभ्यन्तरप्रयत्नः कः इति चेत् विवृतं स्वराणाम् ऊष्मणाञ्च इति वचनमस्ति। तस्मात् ओ औ इति अनयोः उच्चारणस्थानं तुल्यम्, आभ्यन्तरप्रयत्नः अयं तुल्यः वर्तते। तर्हि ओकार उकारयोः सावर्ण्यं प्राप्तम्। तत् न भवति। कुतः इति चेत् पृथग् उच्चारणसामर्थ्यात्। अत्र माहेश्वरसूत्रेषु द्वयोः पृथग् उच्चारणं कृतमस्ति, तस्मात् अनयोः सावर्ण्यं न अभिप्रेतम् इति भाति। एवम् अत्र प्राप्तमपि सावर्ण्यं, वचनं यद्यपि नास्ति, स्पष्टं वचनं नास्ति यत् अनयोः सावर्ण्यं मास्तु, तथापि इदं अ, एवं सावर्ण्यम् अत्र सावर्ण्यविषयः अत्र एतद्विषये बोद्धव्यः। एवञ्च इतोपि एकः विषयः अवशिष्टोऽस्ति। उम्, ऋ लृ वर्णयोः मिथः सावर्ण्यं भवति वा इति विषये ऋ ऋकार लकारयोः सवर्णविधिः इति एकं वार्तिकमस्ति। विषयः दत्तः। ऋकार लकारस्य तत्र योजना कर्तव्या। पश्यामि तावत् कुत्रचित् लब्धश्चेत् आनीय योजयामि। वर्णमालायां शक्यते लकार, तस्य टङ्कनं न सम्भवति, तस्मात् क्लेशः जायते।
ऋकार लकारयोः ऋकार लकारयोः सवर्णविधिः इति वार्तिकमस्ति। इदं वार्तिकम् आधृत्य एव इदं वार्तिकम् आधृत्य एव अ, वैयाकरणसिद्धान्तकौमुद्यां लघुसिद्धान्तकौमुद्याम् एवम् उक्तमस्ति ऋ लृ वर्णयोः मिथः सावर्ण्यं वाच्यम् इति तत्र वचनमस्ति। परन्तु इदं न वार्तिकं, मूलं वार्तिकम् एवमस्ति। ऋकार लकारयोः सवर्णविधिः इति वार्तिकमस्ति। परन्तु तादृशं तत्तुल्यार्थकम् इदं वचनमस्ति, तस्मात् इदमेव प्रायः अङ्गीक्रियते। तस्मात् अत्र ऋकार लकारयोः मिथः सावर्ण्यं वाच्यम् इति वार्तिकं तत्र तत्र प्रसिद्धं दृश्यते। परन्तु वार्तिकवचनं तु एवमस्ति, ऋकार लकारयोः सवर्णविधिः इति। अर्थस्तु समानः एव। तत्र ऋकारस्य उच्चारणस्थानं ऋ टु रषाणां मूर्धा इति वचनमस्ति। ऋटुरषाणां मूर्धा इति वचनमस्ति। लकारस्य लु टु लसानां दन्ताः इति उच्चारणस्थानम् अस्ति। तर्हि अत्र ऋकारस्य उच्चारणस्थानं मूर्धा, लकारस्य उच्चारणस्थानं दन्ताः, द्वयोः उच्चारणस्थाने भेदः वर्तते, सादृश्यं नास्ति। तस्मात् अनयोः सावर्ण्यं न भवति, सावर्ण्यं न प्राप्तं, परन्तु तत् अपेक्षितमस्ति। अनयोः सावर्ण्यम् अपेक्षितमस्ति। तदर्थम् अत्र इदं वचनम् आगतम्। यत् स्वभावतः न भवति तद् वचनेन साध्यते, तस्मात् अत्र इदं वचनम् आगतम्। एतद् वचनं किं करोति चेत् ऋकार लकारयोः सवर्णविधिः, ऋकारः लकारस्य सवर्णः, लकारः ऋकारस्य सवर्णः इति अत्र अपेक्षितमस्ति। एवम् अत्र सवर्णविषये एते केचित् विषयाः अत्र सन्ति। एतेषाम् अस्माभिः आलोचना कृता। एकं तु क्वचित् सावर्ण्यम् इष्टम् अपि न प्राप्नोति, तद्वचनबलात् आनीतम्। क्वचित् अनिष्टं सावर्ण्यम् आगतं, तद्वारितम्। ऋकार लकारयोः सावर्ण्यम् अपेक्षितम् आसीत्, तत् स्वतः न भवति, तस्मात् ऋकार लकारयोः सवर्णविधिः इति वचनेन तद् आनीतम्। स्वराणाम् ऊष्मणाञ्च अथवा स्वराणां व्यञ्जनानाञ्च सावर्ण्यं प्राप्तं। तद्वारणाय नाज्झलम् इति सूत्रप्रयासः कृतः इति एवं रूपेण अत्र वारणं कृतम्। अपि च ह्रस्वस्य अवर्णस्य प्रयोगे संवृतं, प्रक्रियादशायां तु विवृतमेव इति एवं रूपेण आभ्यन्तरप्रयत्नविषये उक्तमस्ति। तत् कथं ज्ञायते इति चेत् अ इति यत् सूत्रमस्ति तस्मात् इदं ज्ञायते। एवं रूपेण अयं सवर्णविषयः वर्तते, सवर्णनिर्णयविषयः। इतः परम् अस्माभिः सवर्णः निर्णीतः एतावता।